योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः, भगवन्तः रसराजप्रभवः, भगवन्तः पुराणपुरुषोत्तमाः, अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेपि सज्जनाः स्वजनाः। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोरवात्सल्येन अद्य पुनरेकवारं चैत्रमासे कृष्णपक्षे द्वादश्यां भृगुवासरे एतदनुसारम् एप्रिल् मासस्य 25तमे दिनाङ्के 25 वर्षे विद्याव्यासंगं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां श्रीमच्छङ्कराचार्याणां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सुविराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं वयं सद्ग्रन्थं सेवयामः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः आचार्यचरणाः जगद्गुरवः श्रीमच्छङ्कराचार्याः किं त्यक्त्वा किं कर्तव्यमस्ति इति सूचितवन्तः प्रोक्तवन्तः। तच्च अस्माभिः व्याख्यानाभ्यां कदाचित् ध्यानेन श्रुतम्। इतः परम् अग्रिमा यात्रा वर्तते। अत्र च भगवत्पादाः कथयन्ति लोकवासनया जन्तोः शास्त्रवासनयापि च देहवासनया ज्ञानं यथावन्नैव जायते। सरलः श्लोकः अस्ति, विषयः जटिलः अस्ति। आदौ पदच्छेदः। लोकवासनया जन्तोः शास्त्रवासनया अपि च देहवासनया ज्ञानं यथावत् न एव जायते इति पदच्छेदः। अत्र भगवत्पादैः पुनः त्रयः तादृशाः विषयाः प्रतिपादिताः सन्ति। यैः विषयैः यथावत् ज्ञानं प्राप्तव्यमस्ति तद्ज्ञानं न प्राप्यते। अर्थात् अत्र भगवत्पादाः कथयन्ति
यथा उपनिषत्सु तिस्रः एषणाः प्रतिपादिताः सन्ति तद्वदत्र तिस्रः वासनाः प्रतिपादिताः सन्ति। यथा तिस्रः एषणाः सन्ति तत्र प्रथमा वर्तते लोकेषणा अर्थात यशोलिप्सा। जगति सर्वेपि मां विद्युः एवं च मम यशः सर्वेभ्यः अधिकः भवतु इति एका भावना जनमानसे भवति, जनानां मनसि भवति। यद् मम ख्यातिः भवतु, मम उन्नतिः भवतु, मम प्रगतिः भवतु, तेन यशोलाभः भवतु इति लोकेषणा वर्तते। प्रायः सर्वेषां मनसि एतादृश एकः भावः भवति, यत् जगति मम ख्यातिः भवतु येन सर्वे मां विद्युः। द्वितीया एषणा उपनिषत्सु प्रदत्ता वर्तते वित्तेषणा अर्थात सर्वाधिकं धनं मम पार्श्वे भवतु। अहं धनवान् भवितुम् इच्छामि। धनवान् भवितुम् इच्छामि एतद् असत्यं नास्ति, भवतु, किन्तु दुःखस्य कारणं तदस्ति यद् अहं सर्वेभ्यः अधिकं धनम् इच्छामि। दुःखस्य प्रारम्भः ततः भवति। अहं सुखी भवितुम् इच्छामि एतद् दुःखस्य वार्ता नास्ति, किन्तु दुःखस्य वार्ता सा वर्तते यद् अन्येषां यत् सुखमस्ति तस्मात् अधिकं सुखं मम पार्श्वे भवतु, इयं दुःखस्य वार्ता अस्ति। अनेन दुःखारम्भो भवति। अतः वित्तेषणा अपि तादृशी भवतु यद् मम पार्श्वे सर्वाधिकं धनमागच्छेत्, अहं धनवान् भवितुम् इच्छामि, मम पार्श्वे वैभवः भवतु। तर्हि अत्र उपनिषत्सु द्वितीया इयम् एषणा प्रदत्ता। तृतीया एषणा प्रदत्ता वर्तते पुत्रेषणा। अत्रापि तथा उक्तं यत् मम सन्ततिर्भवतु, वंशवृद्धिर्भवतु, एवं च सः अपि एकः उत्तमः पुत्रः भवेत् येन मम ख्यातिः भवेत्, सः अपि धनवान् भवेत्, सः अपि मम धनं यदि रक्षति चेद् वरम्। एवं प्रकारेण तत्र तिस्रः एषणाः प्रदत्ताः सन्ति। अत्र भगवत्पादैः तिस्रः वासनाः प्रदत्ताः सन्ति। त्रिविधा वासना वर्तते। तत्र प्रथमा वासना का अस्ति तर्हि उक्तं लोकवासनया जन्तोः। जन्तु शब्दः अस्ति, जन्तुः। जन्तु शब्दस्य अर्थः भवति जीवः। अत्र विशेषतः अर्थः कृतः वर्तते मनुष्यः। यस्मिन् जीवः सः जन्तुः। यस्मिन् जीवः सः जन्तुः। तर्हि अस्मासु जीवः अस्ति, किन्तु मनुष्यस्य यः स्वभावः सः स्वभावः अन्येभ्यः जीवेभ्यः विलक्षणः। अन्येभ्यः जीवेभ्यः विलक्षणः स्वभावः एतादृशमपि वक्तुं शक्यते। अन्येभ्यः जीवेभ्यः विचित्रः स्वभावः वा विचित्रः जीवः इदमपि वक्तुं शक्यते। यथा मनुष्यः विलक्षणः अस्ति तद्वद् मनुष्यः विचित्रः अपि अस्ति। किमर्थं? तर्हि तत्र एतत्त्रयं भवति यद् अन्येषु जीवेषु एतत्त्रयं न भवति। तर्हि तत्र प्रथमम् उक्तं लोकवासनया। लोकवासनया एका भवति लोकवासना। लोकवासना अर्थात् अस्माभिः यथा तिस्रः एषणाः ज्ञाताः तत्र प्रथमा एषणा आसीत् लोकेषणा। एकः जीवः
वा एकः मनुष्यः तादृशः अस्ति यः सदा सर्वदा लोकानुसरणं करोति। केचन वदन्ति समयेन सह जगता सह चलनीयं चालनीयं भवेत्, नान्यथा वयं पृष्ठे भवामः। जगत् येन मार्गेण गच्छति तेन मार्गेण अस्माभिः गन्तव्यं भवति। समयस्य या आवश्यकता अस्ति सा आवश्यकता पूरणीया भवति। समयः यथा सूचयति तथा कर्तव्यं भवति। इतोपि इदानीं काले अपि भवन्तः प्राचीनाः सन्ति यत् पुरातनमेव विचारयन्ति, भूतकालीनम् एव वातावरणं चिन्तयन्ति। वर्तमानकाले समाजः कुत्र गतः कुत्र गच्छति, भवन्तः पृष्ठे सन्ति, कीदृशाः भवन्तः? तर्हि एवं प्रकारेण यदि मनुष्यः विचारयति, अन्ये जीवाः तथा न विचारयन्ति। तेषां जीवनशैली पुराकाले यादृशी आसीत् तादृशीरेव जीवनशैली अद्यापि वर्तते। मनुष्यः किं विचारयति? न जगत् इदानीं येन मार्गेण गच्छति, यस्यां दिशि गच्छति, मयापि तस्यां दिशि तेन मार्गेण गन्तव्यं, सः तथा विचारयति। अतः मनुष्यस्य स्वभावे जीवने प्रकृतौ किम् आगच्छति? तर्हि लोकवासनया। इयम् एका लोकवासना वर्तते। यथा लोकः खादति, यथा लोकः अटति, भ्रमति, गच्छति, जीवति, सुखम् अनुभवति, तथा लोकानुसरणं तद्वदत्र इयमपि एका वर्तते लोकवासना। अर्थात् जगतः पृष्ठे पृष्ठे धावनम्। मम निकटे यः निवसति सः कस्यां जीवनशैल्यां जीवति, सः कीदृशं यानम् आनयति, सः स्वस्य गृहे केन प्रकारेण धनव्ययं करोति, एवं च वैभवसुखं प्राप्नोति, मयापि तद्दृष्ट्वा तथैव कर्तव्यं भवति। नान्यथा अहं पृष्ठे अस्मि, ते अग्रे सन्ति, एतादृशी भावना आगच्छति। एवं प्रकारेण केचन विचारयिष्यन्ति इति धिया अयं सामान्यः जनः अपि तथा करोति। तस्य बालकः आङ्ग्लशिक्षणाय विदेशं गतवान्, अतः मयापि तादृशं किमपि कर्तव्यं भवति। सः तु एवं प्रकारेण धनरक्षणं करोति, एतस्मिन् वित्तकोशे धनं स्थापयति, मयापि तथा कर्तव्यं भवति। सः जनः इदं यानं क्रीतवान्, मयापि तादृशं यानं क्रेतव्यं भवति, नान्यथा अहं पृष्ठे अस्मि। अतः जनानां लोकानां यत् जीवनम् अस्ति, जगत् प्रति यः दृष्टिकोणः अस्ति, तद्दृष्ट्वा अस्माभिरपि तथैव कर्तुम् आयासः क्रियते। सा एका वासना वर्तते। सः तथा करोति, तस्य सामर्थ्यम् अस्ति इति कृत्वा सः तथा करोति। मम सामर्थ्यं तादृशं नास्ति चेत् अहं किमर्थं? यथा अस्माभिः बाल्यावस्थायाम् एका कथा श्रुता आसीत्, यदेकः कूर्मः अस्ति, एकः शशकः अस्ति, तयोर्द्वयोर्मध्ये स्पर्धा भवति, कः झटिति धावति, प्रसिद्धा कथा। किन्तु अत्र लोकवासना अर्थात् समाजेन सह, संसारेण सह, जगता सह अस्माकं स्पर्धा इति लोकवासना। अयं जनः एवं प्रकारेण करोति, एतस्य जनस्य पार्श्वे समीपे एतादृशं यन्त्रमस्ति, मयापि तादृशं यन्त्रं क्रेतव्यम्। एतस्य पार्श्वे यादृशं यानमस्ति, मयापि तादृशं यानम्। एतस्य भवनं यथा विशालमस्ति तथा ममापि। एतस्य भवनं यथा कुत्रचित् नगरे अस्ति, ममापि तथैव भवतु। एतस्य जनस्य सन्तत्यः पुत्राः एवं प्रकारेण तत्र बहिः अनेन विषयेण ते पठन्ति, विज्ञानविषये सन्ति। अस्माकं सामर्थ्यं नास्ति विज्ञानविषये पठनस्य, किन्तु अन्यस्य दृष्ट्वा अस्माभिरपि तथैव क्रियते। पश्चात् वयं गुणाङ्केन शून्यत्वं प्राप्नुमः। को लाभः तेन?
तर्हि स्पर्धात्मकः अयं कालः चलति इति भगवत्पादाः तस्मिन् समये उक्तवन्तः। इयम् अस्ति एका लोकवासना। कः किं करोति, कः केन मार्गेण गच्छति, संसारः कुत्र गच्छति, समाजः किं करोति, जगत् कुत्र गच्छति, तद् मया न द्रष्टव्यमस्ति। मया कुत्र गन्तव्यमस्ति, मम सामर्थ्यं कियदस्ति, अहं किं कर्तुं शक्नोमि, परमार्थरूपेण पारमार्थिकदृष्ट्या मम किं दायित्वं, मम किं सौभाग्यं, तद्विचिन्त्य मया तत् कार्यं कर्तव्यमस्ति। किन्तु लोकवासनया, लोकवासनाकारणेन अयं जन्तुः, अयं जीवः, अयं मनुष्यः, अयं मानवः बहु पीडितः भवति, दुःखितः भवति। मया तद् न कर्तव्यं। स्पर्धा इति अयम् एकः शब्दः मानवेनैव पालितः रक्षितः वर्तते। अन्येषु जीवेषु स्पर्धा नास्ति। इयं तु अत्र अस्माभिः कथा पठिता। यद् एकः कूर्मः अस्ति, एकः शशकः अस्ति, तयोः द्वयोः मध्ये धावनस्पर्धा भवति। कः अधिकं झटिति धावति इति स्पर्धा भवति। वस्तुतः तादृशः प्रसङ्गः नास्ति। कूर्मः स्वगत्या चलति, शशकः स्वगत्या धावति। किन्तु मनुष्यः एकः तादृशः अस्ति, सः तथा विचारयति यद् अनेन सह मम स्पर्धा अस्ति, अनेन सह मम स्पर्धा अस्ति। कस्यापि केनापि सह स्पर्धा नास्ति, मम स्पर्धा मया सह। अस्माभिः यदि स्पर्धायाः विचारः कर्तव्यः अस्ति वा अस्माभिः यदि स्पर्धा कर्तव्या अस्ति चेत् स्वेन सह कर्तव्या, अन्येन सह न कर्तव्या। अस्माभिः अन्येन सह स्पर्धा क्रियते, तेन कारणेन दुःखं समुत्पद्यते। एका मक्षिका भवति, मक्षिका प्रकोष्ठे कदाचित् कुत्रचित् एका मक्षिका भवति, सा उड्डयति। किन्तु इयं मक्षिका कदापि गरुडेन सह स्पर्धां न करोति। यथा गरुडः उड्डयति, मक्षिका अपि उड्डयति, किन्तु मक्षिका जानाति यद् गरुडेन सह मम स्पर्धा शक्या नास्ति, अहं तेन प्रकारेण उड्डयनं कर्तुं न शक्नोमि। तथापि यदि मक्षिका विचारयति यद् मया गरुडवत् उड्डयनं कर्तव्यमस्ति, उड्डयितुम् अहम् इच्छामि चेत् तत्र एकः एव उपायः अस्ति। कः उपायः? यदि सा मक्षिका गरुडे उपविशति एवं च पश्चात् गरुडः उड्डयति चेत् मक्षिका अपि तेनैव प्रकारेण उड्डयति। श्रीमद्भागवत महापुराणे प्रथमस्कन्धे प्रायः प्रथमस्कन्धे तादृश एकः प्रसङ्गः वर्तते। तद्वत् यथा पक्षिणः सन्ति किन्तु सर्वेषामपि पक्षिणाम् उड्डयनक्षमता भिन्ना भिन्ना वर्तते। उड्डयनक्षमता भिन्ना भिन्ना अस्ति। यथा बाल्यावस्थायाम् अस्माभिः सापि कथा श्रुता वर्तते। यदि एकः काकः हंसेन सह उड्डयितुं स्पर्धां करोति, हंसः कथयति मम सामर्थ्यं नास्ति, काकः कथयति न न स्पर्धां कुरु, मादृशः अन्यः संसारे अन्यः कश्चिदपि जन्तुः जीवः तादृशः नास्ति यदेवं प्रकारेण उड्डयितुं शक्नोति। हंसः कथयति अहम् आदौ एव स्वीकरोमि यद् भवान् उत्तमपद्धत्या उत्तमरीत्या बहुभिः प्रकारैः उड्डयितुं सामर्थ्यम् आदधाति, किन्तु मम तत् सामर्थ्यं नास्ति। काकः कथयति न न एवं न कर्तव्यं भवति, आदौ स्पर्धां कुरु। प्रसङ्गः अस्माभिः बाल्यावस्थायां पठितः वर्तते। पश्चात् हंसः कथयति तर्हि अस्तु, एतावान् आग्रहः अस्ति चेत् किं कर्तव्यं, किन्तु मम एकः समयः अस्ति। अत्र समयः नाम शर्त्, कण्डिशन्। एकः मम समयः अस्ति, समुद्रमार्गे अस्माभिः उड्डयनं कर्तव्यमिति। काकः कथयति उड्डयनं कर्तव्यमस्ति, उड्डयनं तु आकाशे भवति, समुद्रमार्गे न भवति। किन्तु तथापि यदि त्वं कथयसि आकाशमार्गे अर्थात् यत्र समुद्रः अस्ति तस्य उपरि आकाशमार्गे अस्माभिः उड्डयनं कर्तव्यं चेत् अहं तत्रापि सन्नद्धोऽस्मि, सिद्धोऽस्मि, आगच्छतु। हंसः पश्चात् तत्र गच्छति। समुद्रमार्गेण यदा उड्डयनं कर्तव्यं भवति चेत् मध्ये उपवेशनं कर्तुं विश्रामं प्राप्तुम् अवसरः न लभ्यते। काकेन तद् न विचारितं। हंसः उड्डयति, काकोऽपि उड्डयति, किन्तु काकः बहु विचित्रः अस्ति। सा अस्माभिः कथा श्रुता वर्तते। वास्तविकरूपेण तयोर्द्वयोर्मध्ये एवं प्रकारेण स्पर्धा जाता इति न,
किन्तु समाजे केचन मानवाः काकसदृशाः भवन्ति, केचन हंससदृशाः भवन्ति। तद् दर्शयितुं प्राणिनां कथया उपदेशः प्रदत्तः वर्तते। यथा पञ्चतन्त्रं, हितोपदेशः, एते सर्वेपि ग्रन्थाः तादृशाः यत्र प्राणिनां प्रसङ्गैः मानवाय उपदेशः प्रदत्तः वर्तते। समाजेपि केचन जनाः काकसदृशाः भवन्ति, केचन हंससदृशाः भवन्ति। तर्हि सः काकः पुनः बहु विविधरीत्या उड्डयनं करोति। हंसः सततगत्या एकया धारया प्रवाहेण धाराप्रवाहेण स्वशैल्या सम्यक् प्रकारेण सः उड्डयति। काकः तु एवं प्रकारेण तस्य उपरि गच्छति, पुनः अधः गच्छति, अत्र वामतः दक्षिणतः एवं प्रकारेण सः उड्डयति। काकः मध्ये मध्ये वदति, एवं प्रकारेण उड्डयितुं न जानासि, तर्हि किमर्थं मया सह स्पर्धा त्वया विहिता। हंसः तथापि किमपि न वदति, तूष्णीं स्वकीयम् एकं कार्यं साधयति, धैर्येण शान्त्या लयेन सातत्येन सः हंसः उड्डयति। एकः कालः तादृशः आगतः यत् काकेन बहु विविधपद्धत्या आकाशे उड्डयनं विहितं। पश्चात् सः काकः क्लान्तः जातः, श्रान्तः जातः। सः विचारयति, इदानीं तु उपवेशनस्य आवश्यकता वर्तते, मम या क्षमता आसीत् सा क्षमता तु पूर्णा जाता, अत्र कुत्रचित् मया विश्रामः प्राप्तव्यः भविष्यति चेत् कुत्र विश्रम्यते, कुत्र विश्रामस्थानं? सः न जानाति। विश्रामस्थानमेकं कविवरवचसां जीवनं सज्जनानाम् इति काकः न जानाति इति कृत्वा सः विचारयति, अत्र समुद्रमार्गे तु उपवेशनस्य किमपि स्थानं न लभ्यते, तर्हि कुत्र? पश्चात् सः काकः बहु भ्रमितः भवति। तस्य वेपथुश्च शरीरे मे रोमहर्षश्च जायते, एवं प्रकारेण या स्थितिः अर्जुनस्य जाता आसीत् भगवद्गीतायां प्रथमे अध्याये, तद्वत् एतस्य काकस्य स्थितिः सञ्जाता। पश्चात् सः काकः प्रार्थयति, इदानीं तु मम क्षमता नास्ति, मम या ऊर्जा आसीत् सा इदानीं पूर्णतां प्रति गच्छति, अत्र उपवेशनस्य स्थानं नास्ति, एवं च उड्डयने इदानीं मम सामर्थ्यं नास्ति, एवमेव यदि भविष्यति चेदहम् अत्र जले पतिष्यामि, मम प्राणाः गमिष्यन्ति, हे हंस कृपया मां रक्षतु। पश्चात् हंसः कथयति, किमर्थं तर्हि स्पर्धा कर्तव्या, एतादृशी स्थितिः आगच्छति चेत्? हंसः नाम कश्चित् सज्जनः जीवः। पश्चात् सः हंसः कथयति, अस्तु तर्हि एतादृशी स्थितिः अस्ति चेदेकं कार्यं कुरु, मम पीठे इदानीं त्वम् उपविश, त्वां नीत्वा अहं गच्छामि। पश्चात् काकः तत्र उपविशति, एवं च स्वप्राणान् रक्षति। एवं च हंसः तस्य रक्षां कृत्वा पुनः तेनैव समुद्रमार्गेण पुनः तटं प्रापयति, आगच्छति, कार्यं पूर्णं भवति। स्पर्धा जाता तयोर्द्वयोर्मध्ये, खगयोः मध्ये स्पर्धा जाता, किन्तु सा स्पर्धा संकेतमात्रेण वर्तते। वस्तुतः सा स्पर्धा मनुष्यस्य मनुष्येण सह वर्तते, मानवस्य मानवेन सह वर्तते। अद्यावधि अस्माभिः तादृशं कुत्रापि न विलोकितं यद् अन्यैः जीवैः परस्परम् एवं प्रकारेण स्पर्धा कृता वर्तते। एकः मृगः वने तथा तादृशं किमपि कदापि न वदति यद् मम धावनशक्तिः अस्ति, अहं बहु झटिति धावामि, अतः मम सामर्थ्यमस्ति, हे सिंह मया सह स्पर्धां कुरु। सिंहः तथा स्पर्धां न करोति। तद्वत् सिंहस्य यः एकः गुणपक्षः अस्ति, सिंहे यत् सामर्थ्यम् अस्ति तादृशं सामर्थ्यम् अन्येषु जीवेषु नास्ति चेत् सिंहः अपि स्पर्धां कर्तुम् अन्यं न योजयति, न प्रेरयति। कथनस्य तात्पर्यं, मनुष्येणैव अयम् एकः रोगः पालितः वर्तते। सः रोगः कः? स्पर्धा। सः रोगः कः? जगद्दर्शनम्। जगत् केन मार्गेण गच्छति, कः जनः केन प्रकारेण जीवति, केन प्रकारेण जीवितव्यं। तर्हि शास्त्रेषु उक्तं वर्तते यद् मनुष्यस्य आवश्यकता का वर्तते, तर्हि निवासाय एकं लघुभवनं भवेत् वा बृहद्भवनं भवेत्, किन्तु भवनमस्ति, गृहमस्ति चेत् तत्र स्थातव्यं। किन्तु वैभवपूर्णं विशालम् एव भवनमस्ति, तादृशं भवनं यावद् न प्राप्यते, यावद् न निर्मीयते, तावत् कालपर्यन्तम् अहं कथं जीवितुं शक्नोमि। भोजनम् अस्माकम् आवश्यकता वर्तते चेत्
लघु भोजनं स्वल्पं भोजनम् अस्माभिः प्राप्यते। यदि सुवर्णपात्रेषु रजतपात्रेषु एव भोजनं क्रियते चेदेव वैभवपूर्णं भोजनमस्ति। अस्माभिः मृण्मयपात्रे वा सामान्यपात्रे भोजनं स्वीक्रियते तर्हि तद् भोजनं नास्ति, तद् भोजनमपि भोजनमस्ति। एवं च वस्त्राणि वा वस्त्रम् अस्माकम् एका आवश्यकता वर्तते, अर्थात् जलम् अन्नं च भूतले निवासाय एकं स्थानं वर्तते, भोजनाय आहारः अस्माभिः प्राप्यते, एवं च पानाय जलमस्ति, एवं च धारणाय वस्त्राणि सन्ति। न तस्य पार्श्वे तु प्रतिदिनं सः नूतनं वस्त्रं धृत्वा गच्छति। एकस्मिन् मासे एकमेव वस्त्रं द्वितीयवारं सः न धरति, प्रतिदिनं नवं वस्त्रं वर्तते। अतः मम पार्श्वे तु तावन्ति वस्त्राणि न सन्ति, मया किं कर्तव्यम्? एवं प्रकारेण सः विचारयति, तेन कारणेन सः दुःखी भवति। पश्चात् सः ऋणं करोति, वित्तकोशात् धनं स्वीकरोति, अन्यस्मात् धनं स्वीकरोति, एवं च तां स्पर्धां पूरयति। स्पर्धाकारणेन मनुष्यः दुःखी अस्ति। भवतु तस्य भवनं यादृशं तादृशं भवतु, मम क्षमतानुगुणं वर्तते। तस्य गृहं तस्य भवनम् अस्ति, मम गृहं मम भवनम् अस्ति। अर्थात् अन्यस्य प्रासादं दृष्ट्वा अस्माभिः कदाचिदपि स्वकुटीरं न नाशनीयम्। भवतु भवनं विशालम् अस्ति, किन्तु तस्य भवनं विशालम् अस्ति चेत् मम पार्श्वे मम यत् कुटीरम् अस्ति सा एवं प्रकारेण वर्तते चेत् एवं प्रकारेण भवतु। किन्तु मनुष्यस्य स्वभावः अन्यस्य सुखं द्रष्टुं न शक्नोति, पुनश्च स्पर्धां करोति। यदि एतादृशमेव कर्तव्यं भवति चेत् अहमपि तथा करिष्यामि, अहम् आदौ ऋणं स्वीकरिष्यामि, एवं च तेन कारणेन इदं साधयिष्यामि। एतादृशः भावः वर्तते। कारणं जगतः एव विचारं करोति, जगदीशस्य विचारं न करोति, आत्मनः विचारं न करोति इति कृत्वा सः दुःखी अस्ति। इयमपि एका वासना अस्ति इति अत्र भगवत्पादाः कथयन्ति। लोकवासनया, अत्र लोकवासनया इति तृतीया एकवचनं वर्तते। मूलतः शब्दः अस्ति लोकवासना। यथा रमा शब्दः चलति तद्वद् लोकवासना शब्दः चलति। लोकवासनया रमया जन्तोः अत्र द्वितीया वासना पुनः प्रदत्ता वर्तते। शास्त्रवासनया, शास्त्राणाम् अध्ययनं, शास्त्राणां ये सिद्धान्ताः सन्ति, शास्त्रेषु यद् ज्ञानं निहितम् अस्ति तदपि मया यथा कथमपि प्राप्तव्यं वर्तते। सः एतावत् जानाति, अहं किमर्थं न जानामि। सः सत्वरं सर्वं वदति, अहं किमर्थं न वदामि। सः प्रत्युत्पन्नमत्या सर्वं वदति, सः सर्वं कण्ठस्थं करोति, अहं किमर्थं न करोमि। मत्तः किमर्थं न भवति, मयापि एतद् कर्तव्यम्, इदमपि शास्त्रं पठनीयम्, इदमपि शास्त्रं पठनीयम्, एतदपि श्रोतव्यम्, एतदपि श्रोतव्यम्। तर्हि अत्र भगवत्पादाः कथयन्ति इयमपि एका वासना वर्तते। यावदागच्छति, यदागच्छति, यत् श्रूयते, यत् प्राप्यते, यद् ज्ञायते तत् पर्याप्तम् अस्ति। शास्त्रेषु उक्तं वर्तते यत् सन्तोषः त्रिषु कर्तव्य, स्वदारे भोजने धने त्रिषु चैव न कर्तव्य, स्वाध्याये जपदानयोः। तर्हि शास्त्राणाम् अध्ययने सन्तोषः न कर्तव्य इति कुत्रचित् सुभाषिते उक्तमस्ति, किन्तु अत्र भगवत्पादाः कथयन्ति इयमपि एका शास्त्रवासना वर्तते। यद् मया एतदपि पठनीयमस्ति, अयमपि ग्रन्थः कण्ठस्थः कर्तव्यः वर्तते, इदमपि कर्तव्यम्, इदमपि कर्तव्यम्, इयमपि एका वासना वर्तते इति कृत्वा शास्त्रेषु उक्तं वर्तते उत्तमा सहजावस्था। सहजावस्थायां यावद् भवति, यद् भवति तावदस्माभिः कर्तव्यम्, ततोप्यधिकं किमपि न कर्तव्यम्। किन्तु सहजावस्था कदा आगच्छति तदपि शास्त्रेषु एव उक्तं वर्तते। सद्गुरोः करुणा यदि सद्गुरुः करुणां वर्षति, यदि सद्गुरुः करुणां करोति तदानीमेव सहजावस्था आगच्छति जीवने, नान्यथा सहजावस्थापि नागच्छति। दुर्लभो विषयत्यागः दुर्लभं तत्त्वदर्शनं दुर्लभा सहजावस्था सद्गुरोः करुणां विना। अत्र उक्तं वर्तते एतत् सर्वं दुर्लभम् अस्ति। विषयत्यागः अर्थात् लोकवासना त्याज्या अस्ति, किन्तु दुर्लभा अस्ति, त्याक्तुं न शक्यते। तद्वत्
दुर्लभम तत्वदर्शनम, यदि तत्वदर्शनम कर्तव्यमस्ति, आत्मदर्शनम कर्तव्यमस्ति, तदपि दुर्लभम अस्ति। दुर्लभा सहजावस्था, सहजावस्थायां जीवितुं कष्टं वर्तते। कारणं यावत् कालपर्यन्तं कश्चित् सद्गुरुः कृपां न करोति तावत् कालपर्यन्तं सहजावस्थापि नागच्छति, सा अवस्थापि दुर्लभा वर्तते। किन्तु यदि एकवारं कश्चित् सद्गुरुः कृपां वर्षति चेत् सुलभो विषयत्यागः, बहु सुलभतया विषयाणां त्यागः भवति। सुलभं तत्वदर्शनम्, आत्मदर्शनमपि बहु सुलभतया भवति। नायमात्मा प्रवचनेन लभ्यः इति उपनिषत्सु उक्तं। तर्हि किं प्रवचनं न कर्तव्यं? तर्हि प्रवचनं न श्रोतव्यम्? अनेन प्रवचनेन, अनेन श्रवणेन पात्रता आगच्छति, अनया पात्रतया परमात्मा स्वीकरोति इति कृत्वा पुनः उपनिषत्सु एव उक्तं वर्तते, यमेवैष भृणुते सतेन लभ्यः। सः यस्य चयनं कर्तुम् इच्छति स एव तत्र गच्छति, सर्वेपि न गच्छन्ति। भूतले बहवः जनाः सन्ति, किन्तु प्रवचनं कर्तुं परमात्मना अत्र अनुग्रहः कृतः, प्रवचनं श्रोतुं भवत्सु अनुग्रहः कृतः। यमेवैष भृणुते सतेन लभ्यः, सः यस्य उपरि कृपां वर्षति स एव सर्वं प्राप्नोति। तर्हि सुलभा सहजावस्था सद्गुरोः करुणा, यदि सद्गुरुः करुणां करोति चेत् सहजावस्था आगच्छति। यद् प्राप्तं तत् पर्याप्तं। मम पार्श्वे यदस्ति तेन अहं सुखी अस्मि, अन्यस्य दृष्ट्वा मया दुःखं न प्राप्तव्यम्, अन्येन सह मया स्पर्धा न कर्तव्या। तस्य पार्श्वे एवं प्रकारेण इदमस्ति चेत् मम पार्श्वेपि तेनैव प्रकारेण तद् भवतु, एतादृशः हठाग्रहः मया न रक्षणीयः। तस्माद् वरं यदस्ति तद् एतस्मिन् अहं सन्तोषम् अनुभवामि। तर्हि कथनस्य तात्पर्यम्, अस्माकं भारतीयपरम्परायाम् एकः सन्तोषः तादृशः शब्दः अस्ति, एतद् यस्य पार्श्वे अस्ति, सन्तोषशब्दः यस्य पार्श्वे अस्ति सः सर्वथा सुखी अस्ति। यथा संन्यासे सर्वथा सुखं तद्वत् सन्तोषे सर्वथा सुखं। यदि मनुष्यः सन्तुष्टः अस्ति चेत् सः सुखी अस्ति। असन्तुष्टा द्विजा नष्टा, यदि कश्चित् द्विजः अर्थात् उपवीतं धारयति सः द्विजः, सः ब्राह्मणः भवतु, क्षत्रियः भवतु वा वैश्यः भवतु, किन्तु यदि असन्तोषः अस्ति चेत् सः नष्टः। असन्तुष्टा द्विजा नष्टा। विद्वान् ब्राह्मणः भवति, किन्तु यदि सन्तोषः नास्ति चेत् तस्य वैदुष्यमपि किमपि कार्यं न करोति, किमपि कर्तुं न प्रभवति। अतः अत्र उक्तं शास्त्रवासनयापि, अपि अत्र पुनः योजितं, शास्त्रवासनया अपि अनेनापि मनुष्यः दुःखी भवति। अतः शास्त्रवासना अपि त्याज्या। मया एतावत् पठनीयमस्ति, एतत् सर्वं कण्ठस्थीकरणं कर्तव्यमस्ति, मया अत्र सभायां गन्तव्यं, मया अत्र शास्त्रार्थः कर्तव्यः, सर्वेषु मम ख्यातिः भवेत्, एवं प्रकारेण सर्वेपि सर्वेषां मुखे तथा भवतु यद् अयं सम्यक् विद्वान् अस्ति, अयं पञ्चाननः, शास्त्रपञ्चाननः अस्ति। तर्हि एवं प्रकारेण श्रवणेन कः लाभः? समाजः अद्य शास्त्रपञ्चाननं वदति, पश्चात् द्वितीयदिवसे कदाचित् अयमेव मूर्खः अस्ति एवं प्रकारेण अपि वक्ष्यति। कस्य विश्वासः कर्तव्यः? अर्थात् जनावलोकनं न कर्तव्यं, जगदावलोकनं न कर्तव्यम्, आत्मदर्शनं कर्तव्यम् इति धिया शास्त्रवासना अपि त्याज्या। अत्र तदुक्तम्। अन्यच्च उक्तं देहवासनया ज्ञानं यथावन्नैव जायते। पुनश्च देहवासना, देहवासना अर्थात् स्वशरीरपुष्टिः, स्वशरीररक्षणम्, अर्थात् शरीरस्य विशेषतः लालनं पालनम् इति देहवासना। न मम देहाय तु मया एतदेतत् कर्तव्यं भवत्येव, तदहं करोमि। तर्हि सा एका वासना वर्तते, देहवासना। शरीरस्य शृङ्गारः न कर्तव्यः, आत्मनः शृङ्गारः कर्तव्यः। अत्र भगवत्पादाः तस्मिन् सन्दर्भे कथयन्ति। बहवः जनाः तादृशाः समाजे सन्ति ये देहाध्यासिनः सन्ति। देहाध्यासिनः नाम किम्? अयं मम देहः एव मम आत्मा अस्ति, यदि देहस्य रक्षणं क्रियते चेत् सर्वं भवति। शास्त्रेषु शरीरस्य रक्षणं न कर्तव्यमिति न उक्तं वर्तते, किन्तु तस्य पृष्ठे एव अस्माभिः विचारः न कर्तव्यः। महाकविकालिदासेन कुमारसम्भवे उक्तमेव वर्तते, शरीरमाद्यं खलु धर्मसाधनं, शरीरं रक्षणीयं।
किन्तु धर्मसाधनत्वेन रक्षणीय। अहं बहु बलवान् अस्मि, इदं मम शरीरं पश्यन्तु भवन्तः कीदृशं वर्तते, तर्हि लालने पालने दोषाः, शरीरस्य लालने पालने बहवः दोषाः सन्ति। अतः शरीरस्य अधिका चिन्ता न कर्तव्या। शरीरे रोगाः प्रविशन्ति चेत् मनुष्यः पुनः चिन्तितः भवति, किं भविष्यति। अन्यस्य शरीरं दृष्ट्वा, अन्यस्य शरीरसौष्ठवं दृष्ट्वा, अन्यस्य देहकान्तिं दृष्ट्वा, अन्यस्य लावण्यं सौन्दर्यं दृष्ट्वा पुनः सः चिन्तितः भवति, ओ परमात्मना तत्र कीदृशं रूपं प्रदत्तम्, अत्र तु किमपि रूपं न प्रदत्तम्, एतादृशं किमर्थं परमात्मना मया सह कृतम्, एतादृशः भावः तस्य मनसि समुत्पन्नः भवति। तर्हि कथनस्य तात्पर्यं लोकवासनया, शास्त्रवासनया, देहवासनया यथावत् ज्ञानं न जायते। यथावत् ज्ञानं नाम आत्मज्ञानं, यथावत् ज्ञानं नाम मोक्षज्ञानं। तावत् कालपर्यन्तं यथावत् ज्ञानम् अर्थात् ज्ञानस्य यः सारः अस्ति, ज्ञानस्य यद् रहस्यमस्ति, ज्ञानस्य या फलश्रुतिः अस्ति तन्न जायते इति भगवत्पादाः कथयन्ति। तावत् कालपर्यन्तं तन्न भविष्यति। अतः आदौ एतत्त्रयं त्याज्यं भविष्यति। लोकवासनापि त्याज्या, शास्त्रवासनापि त्याज्या, देहवासनापि त्याज्या। एतत्त्रयं यदा त्यज्यते तदा यथावत् ज्ञानं जायते इति अत्र कथनस्य तात्पर्यं। भगवत्पादाः तत् कथयन्ति। अस्माभिः अनेन एतत् स्वीकर्तव्यं। तर्हि अद्य एवं प्रकारेण अस्माभिः एतत् श्रुत्वा स्वमूल्याङ्कनं कर्तव्यं। यद् मयि लोकवासना अस्ति, यद् मयि शास्त्रवासना अस्ति, यद् मयि देहवासना अस्ति, यदि नास्ति चेत् परमात्मनः कृपा अस्ति इति अवगन्तव्यम्। एवं च यथावत् ज्ञानं भविष्यति एतादृश एकः भावः रक्षणीयः। किन्तु यदि वासना अस्ति चेत् तस्याः वासनायाः त्यागं कर्तुम् अहं किं कर्तुं शक्नोमि, त्यागाय किं करणीयं तत् चिन्तनीयम्। अद्य स्वमूल्याङ्कनं कृत्वा एतद् अस्माभिः चिन्तनीयम्। एतावदेव। तर्हि अत्र कालः पूर्णतां प्रति गच्छति। द्वाभ्यां श्लोकाभ्याम् अस्माभिः पुनरेकवारं सत्रमिदं भगवच्चरणयोः समर्प्यते। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।